सर्वे समागताः अत्र तृतीयदिवसस्य द्वितीयसत्रे पुनः सर्वेषां स्वागतं। गोचरणानां चरणयोः साष्टाङ्गं प्रणित्य अस्य तृतीयदिवसस्य द्वितीयसत्रे अहं तेषां गोचरणानां स्वागतं करोमि, वार्षिकं स्वागतं करोमि। साक्षात् मुन्दे अस्मिन् सत्रे अस्मान् सर्वान् अपि उद्बोधयन्तु अन्याः गुरुवः। ठीक है ना, आवाज आ रही है ना, तो पास करिए। सुन लो। ममद्रिते निर्धारितः सर्गः वर्तते, षष्ठः सर्गः। अस्य सर्गस्य सारांशः मया वक्तव्यः। पुनश्च केचन श्लोकाः मन्ये अष्टमात् श्लोकात् दशमं श्लोकं यावत् ये श्लोकाः सन्ति तेषां व्याख्या अपि कर्तव्या इति अस्ति। तत्र मदीयः विचारः वर्तते, अस्मिन् सर्गे यावन्तः श्लोकाः सन्ति तेषां भावः कः वर्तते स पूर्वं ज्ञातव्यः। प्रारम्भः वर्तते अस्य, सतत्र मञ्चेषु मनोज्ञवेशान् सिंहासनस्थान् गोचारवस्तु इतः अयं सर्गः प्रारभते। अत्र महाकवि वदति यत् सः अर्थात् अजः नरलोकपालान् अपश्यत्। नरलोकपालाः ये आसन् राजानः, तान् राज्यः अपश्यत्। कः अपश्यत्? तो सः अपश्यत्, अजः। ते राजानः कुत्र उपविष्टाः आसन्? तो मंचेषु उपविष्टाः आसन्। पुनः राजानः कीदृशाः आसन्? तो मनोज्ञवेशाः। मनोज्ञं वर्तते, मनोज्ञः वर्तते वेशः, रमणीयः वर्तते, आकर्षकः वर्तते वेशः येषां ते। और मंचेषु अपि सिंहासनं स्थापितम् आसीत्, तेषु उपविष्टाः आसन्। और ते नरलोकपालाः देवताः इव, देवाः इव, देवतातोपि अधिक प्रभावाः आसन् ते नरलोकपालाः। अतएव उक्तं मरुताम् आकृष्ट लीलान्। मरुत् शब्दस्य अर्थः वर्तते अत्र देवः। तो
तो मरुताम देवानाम आकृष्ट लीलान नरपालान अपश्यत्। इंदुमत्याः स्वयंवर महोत्सवः प्रारभते। राजानः सर्वे आहूताः सन्ति। तत्र मंचाः निर्मिताः। मंचेषु सिंहासनानि स्थापितानि सन्ति। तेषु रमणीय वेशाः राजानः उपविष्टाः सन्ति। ये देवेभ्यः अपि अतीव रमणीयाः पराक्रमशालिनः सन्ति। एतान् नृपान् स अजः अपश्यत्। सर्वे राजानः अजं दृष्टवन्तः। अजेन सर्वे राजानः दृष्टाः। पुनः राज भी अजः दृष्टः। तो अजः यदा दृष्टः तो अज दर्शनेन सर्वे राजानः इंदुमतीं प्रति निराशाः जाताः। अयम् अजः एव मन्ये वृतः भविष्यति। अस्माकं साफल्यं न संभाव्यते। एतदेव द्वितीये पद्ये प्रतिपादितं वर्तते। रतेर्गृहीतानुनयेन कामं प्रत्यर्पितस्वाङ्गमिवेश्वरेण काकुत्स्थमालोकयतां नृपाणां मनो बभूवेन्दुमती निराशम्। तो नृपाणां मनः इंदुमती निराशं बभूव। केषां तन्नृपाणां कीदृशानां नृपाणां तो काकुत्स्थं आलोकयताम् आलोकयतां पश्यताम्। काकुत्स्थः उच्यते अत्र अजः। ककुत्स्थ नामकः एकः राजा सूर्यवंशे अभवत्। पुरंजय नामकः। तो पुरंजय नामकः राजा इंद्र पक्षतः युद्धं करोति स्म। तो पुरंजयेन उक्तं यत् भवान् वृषभो भव। तो इन्द्रः वृषभ रूपं धृतवान्। तो वृषभस्य गवेन्द्रस्य स्कन्धे उत्थितः यः मांसपिण्डः भवति स ककुत् उच्यते। तत्र ककुदी स्थितः स युद्धं कृतवान्। शिवैव शिवः यथा वृषभे आरूढः सन् युद्धं करोति तथैव शिवलीलां कुर्वन् स पुरंजयः वृषभरूपस्य इन्द्रस्य ककुदी स्थितः सन् युद्धं चकार। पुनः विजिज्ञे च विजयं प्राप्तवान् च। ततः ककुत्स्थस्य यावन्ति अपत्यानि जातानि तदनन्तरं काकुत्स्थ इति तेषां संज्ञा अभवत्। तत् काकुत्स्थम् आलोकयतां नृपाणां मनः इंदुमती निराशम् अभूत्। पुनः अग्रे वर्तते अजः तु राज्यः दृष्टवान्। राजभिः अजः दृष्टः। तो अजः पश्चात् आगतवान्। सर्वे राजानः पूर्वमेव तत्र उपविष्टाः आसन्। और तत्र इंदुमत्याः भ्राता यः आसीत् स भ्राता तम अजं मार्गं दर्शयति।
इतो भवान् एवं कृत्वा आनयति। सर्वे राजानः अपि चिन्तितवन्तः, अधिकम् आदरं प्रदर्शयति। किं कारणं वर्तते? अतएव अत्र वर्तते तृतीये श्लोके वैदर्भ निर्दिष्टम् असौ कुमारः क्लिप्तेन सोपान पथेन मञ्चम् शिलादिभङ्गै मृगराजसावः तुङ्गं नभोत्सङ्गमिवारुः। तत्र अजस्य सिंहासनं सर्वोन्नतम् आसीत्। तत्र अजः उपविवेश, अजः तत्र गत्वा आसीनः अभवत्, आसीतः अभवत्, उपविष्टः अभवत्। कथं? यथा मृगराजशावः, मृगराजस्य सिंहस्य किशोरः यथा नगशृङ्गं तुङ्गं नगोत्सङ्गम् आरोहति, पर्वतस्य उत्तुङ्गम् उत्सङ्गं मने मध्य प्रदेशं या उन्नतं प्रदेशं यथा आरोहति, तथैव उन्नतं तुङ्गं यदासीत् सिंहासनं, तत् सिंहासनं स आरुरोह। यत्र सोपानानां निर्माणम् आसीत्, तर्हि सोपानपथेन गत्वा तत्र मञ्चम् आरुरोह। सारांशः वक्तव्यः। अयं सारांशः अस्ति अस्य पद्यस्य। ततः यदा स उपविष्टः तदा स कीदृशः प्रतीयते? तर्हि उच्यते स अजः गुह इव प्रतीयते। गुहः कार्तिकेयः वर्तते। तत् कार्तिकेयः यथा मयूरे उपविष्टः भवति, मयूरं यदा कार्तिकेयः आरोहति, तो मयूरस्य पक्षेषु अनेके वर्णाः भवन्ति। तथा मयूराधिरूढः कार्तिकेयः भवति, तथैव रत्नवती सिंहासने आरूढः अजः तत्र शोभते स्म। तथैव अजस्य शोभा तत्र जाता। परार्ध्य वर्णास्तरणोपपन्नम् आसेदिवान् रत्नवत आसनं सः, रत्नवत आसनं, रत्नानि प्रशस्तानि यत्र सन्ति आसनं स भूयिष्ठ मा आसीत् उपमेय कान्तिः मयूर पृष्ठाश्रयिणा गुहेन। तो मयूर पृष्ठाश्रयिणा गुहेन, मयूरस्य पृष्ठे पृष्ठं यः आश्रयति, आश्रयितुं शीलं यस्य वर्तते, तेन गुहेन कार्तिकेयेन उपमेया अस्ति कान्तिः यस्य सः। तो उपमेय कान्तिः स आसीत्, अर्थात् मयूराधिरूढः कार्तिकेय इव रत्नवदासनारूढः अजः शुशुभे, शोभितः अभवत्। तदनन्तरं किं जातं? तासु श्रिया राजपरम्परासु प्रभाविशेषोदयदुर्निरीक्ष्य सहस्रधात्मा विभक्तः पयोमुखां शिशुविद्युतेव। स राजपरम्परासु स अजः दुर्निरीक्षः जातः, यतो हि प्रभाविशेषः अजात निःसरति। तो यथा सूर्यात्
प्रभा विशेषः निसरति सूर्य दुर्निरीक्ष भवति एवं द्रष्टुं शक्यते, साक्षात् द्रष्टुं न शक्यते। तो प्रभा विशेषस्य उदयेन दुर्निरीक्षः स राजा अभवत्। श्रिया सौंदर्येण राजपरंपरासु तथा आसीत् सुशुभे यथा मेघः भवति यस्मिन् मेघे विद्युतः चकासति प्रकाशन्ते विद्युतः। तो विद्युत भी विभक्तः यथा मेघः भवति अनेकाः विद्युतः तत्र प्रकाशन्ते मेघः तत्र भवति। तथैव रत्नवती आसने उपविष्टः प्रभा विशेषेण दुर्निरीक्षः स राजा अजः शोभते स्म। देव वृक्षा भवन्ति अनेके नंदनवने सुरद्रुमाः सन्ति। तो सुरद्रुमेषु नंदनवनद्रुमेषु यथा कल्पवृक्षः यः वर्तते पारिजातः यः वर्तते स यथा श्रेष्ठतया प्रतीयते तथैव तेषु राजसु पारिजातः एव श्रेष्ठः स राजा अजः प्रतीयते स्म। तेषां महारहासन संस्थितानां उदारनेपथ्यभृतां समध्ये। तो उदारनेपथ्यभृतः येषां नेपथ्यं वेशभूषादिकम् उदारं महर्घं महत् रमणीयम् आसीत् तेषां राज्ञां मध्ये स अजः तथा राज यथा कल्पद्रुमाणां मध्ये कल्पद्रुम शब्दस्य अत्र लक्षणया अर्थः कृतः वर्तते। सुरद्रुमः माने देववृक्षाः तेषु यथा पारिजातः भवति तथा रघुसूनुः एव रघुपुत्रः एव तत्र सुशुभे। तो यदा स तत्र आसीनः अभवत् तदा किम् अभवत्? पौरजनाः पूर्ववासिनः ये आसन् तेषां पूर्ववासिनां जनानां दृष्टयः तस्मिन् अजे एव पेतुः पतितवत्या। सभी नगरवासियों की दृष्टि उन्हीं अज पर पड़ी। नेत्रव्रजा पौरजनस्य तस्मिन् विवाय सर्वान् नृपतीन् निपेतु। तो सर्वान् नृपतीन् विहाय त्यक्त्वा तस्मिन् अजे एव पौरजनस्य नेत्रव्रजाः निपेतु। कथं? यथा द्विरेफाः भ्रमराः पूर्वं भ्रमराः आसन् कुत्र? पुष्पित वृक्षेषु। पुष्पिताः ये वृक्षाः सन्ति तेषु भ्रमराः भवन्ति। किन्तु यदा कश्चन मदगजः आगच्छति गन्धगजः तो तस्य मदस्य गन्धः पुष्पगन्धेऽपि अधिक रमणीयः भवति। अतः सर्वान् पुष्पितान् वृक्षान् त्यक्त्वा यथा भ्रमराः गन्धगजे पतन्ति तथैव पौरजनानां या पौरजनस्य नेत्रव्रजाः नेत्रसमूहाः सर्वान् राज्यः विहाय तस्मिन्नेव निपेतुः। अर्थात सर्वेभ्यः राजभ्यः सदर्शनीयतमः अभवत्, सदर्शनीयतमः आसीत्।
अत्र पुष्पित वृक्ष सदृशाः के सन्ति ते सन्ति राजानः। तो पुष्पितः यः वृक्षः भवति तत्र फलं भविष्यति एव इति निश्चितं नास्ति। नास्ति पुष्पाणि बहूनि न पतन्ति निष्फलानि भवन्ति। तो एते राजानः पुष्पित वृक्षाः इव सन्ति। एतेषु इन्दुमती रूपं फलं भविष्यति अथवा न भविष्यति इति न वक्तुं शक्यते। अतः अत्र तान् विहाय तस्मिन् नजे निपेतुः अर्थात् अजः दर्शनीयतमः जातः। इदानीं मदीयः श्लोकः आयातः। अथस्तुते बन्धिभिरन्वयज्ञे सोमार्कवंशे नरदेवलोके सञ्चारिते चारुरसारयोनौ धूपे समुत्सर्गबलिरे जयन्ति। इदानीं पद्यत्रयेण एकं वाक्यम् अत्र पूर्णं भवति। तर्हि अस्ति न साहित्य दर्पणे द्वाभ्यां युग्मकं भवति और त्रिभिः किं भवति तद् भवति और अग्रे कलापकं ततः पुल्कं भवति। तर्हि अत्र त्रयः श्लोकाः सन्ति। अत्र क्रिया समाप्तिः भविष्यति। तत्र दशमे श्लोके क्रिया वर्तते विवेश। तो विवेश प्रविवेश किं प्रविवेश कः प्रविवेश अथवा का पद प्रविवेश तर्हि अस्ति कन्या। कन्याया वर्तते अजातोपयमा अजात परिणया यस्याः विवाह न जातः अर्थात इंदुमती। इंदुमती कन्या विवेश। कीदृशी सा कन्या तो क्लृप्त विवाह वेशा। क्लृप्तः वर्तते कृतः वर्तते विवाहस्य वेशा। वेशः यस्याः सा विवाहस्य वेशः यस्याः सा क्लृप्त विवाह वेशा कन्या। और पुनः सा कन्या कीदृशी तो पतिंवरा। पतिवर्णाय या उद्यता वर्तते सा पतिंवरा। तो पतिंवरा क्लृप्त विवाह वेशा कन्या विवेश। पुनः कम विवेश तो मंचांतर राज मार्गम। अन्यः मंचः मंचांतरम इत्यपि समासः भवति। तर्हि अंतर शब्दः यत्र अर्थः भविष्यति अन्यं मंचम किंतु मंचस्तु एक एव वर्तते। तो मंचांतरम इत्यस्य अर्थः क्रियते मंचस्य मध्ये मध्यम मंच मध्यम। अंतर शब्दः अत्र मध्यपरत्वेन व्याख्यातः अस्ति मल्लिनाथेन। तो मंचांतरम यत् वर्तते मंचस्य मध्यम यत् वर्तते तत्र यः राजमार्गः अस्ति। तो मंचांतर राजमार्गम सा विवेश। किं कृत्वा तो अध्यास्य। अध्यास्य माने उपविश्य बैठकर। तो आस उपवेशने धातु अस्ति यदि वर्तते उपसर्गः तदि पूर्वकः वर्तते तर्हि कर्मजत् भवति। आधारः यः भवति तस्य भवति कर्मसंज्ञा। उपान्वद्यां वशः इति अस्ति। तो किम अध्यास्य तो चतुरस्र यानम। तो चतुरस्र यानम यत् वर्तते
तच्चतुरस्रयानम आध्यास्य आरोह्य। चतुरस्रयानम यत्र वर्तते अर्थात शिविका, पालकी इत्यादि हिंदी भाषायां उच्यते। तो शिविकाम आरोह्य, चतुरस्रयानम माने शिविकाम आरोह्य। चतस्रः आश्रयः भवन्ति कोणाः यस्य तत् चतुरस्रयानम्। कीदृशं त मनुष्यबाह्यं, मनुष्येन बाह्यं वोढुं वहनीयं। तो मनुष्याः वाहकाः आसन्, शिविका आसीत्। तां शिविकाम् आश्रित्य विवाहवेशेन सुशोभिता सा कन्या पतिंबरा इंदुमती मंचान्तरस्य राजमार्गं विवेश। पतिंबरा इत्यत्र संज्ञायां भ्रीत्री इत्यादि सूत्रं वर्तते। तत्र खच प्रत्ययः भवति, पुनः मुम आगमः भवति। तो पतिंबरा व्री धातु अस्ति, ततः खच प्रत्ययः अकारः तत्र शेषः भवति, तो वरः भवति। पति वर्तते अत्र, आगमः भवति। खित् प्रत्ययः यदा भवति तर्हि आगमः भवति। अस्तु, तो मनुष्यबाह्यं चतुरस्रयानम् अध्यास्य क्लिप्तविवाहवेशा सा मंचांतर राजमार्गं विवेश। पुनः चतुरस्रयानम् इत्यस्य विशेषणं वर्तते परिवार शोभी। तो परिवार शोभी तत् वर्तते यानं। तो परिवारे तत्र मंचे माने शिविकायाम् आसीना तस्य परिवाराः, तस्याः परिवाराः हिन्दुमत्याः या सख्याः अथवा अन्याः या भवेयुः ताः तत्र आसन्। तो परिवारेण सुशोभितं तत् आसीत् चतुरस्रयानम्। तो परिवार शोभी इति विशेषणं वर्तते चतुरस्रयानम्। नपुंसकलिंगम् अस्ति परिवार। तो एतत्तु वाक्यं वर्तते। अयं श्लोकः अत्रैव वाक्यं पूर्णतां यति। तत् कदा सा मंचांतर राजमार्गं विवेश। कदा विवेश, कस्मिन् सति इति पूर्वम् उच्यते। यस्य भावेन च भावलक्षणम् इति पाणिनेः सूत्रम् अस्ति। अस्य अर्थः वर्तते यस्य भावेन माने क्रियया, क्रियान्तरं माने अन्या क्रिया लक्षिता भवति, ज्ञाता भवति, ततः तद्वाचकात् सप्तमी भवति। यथा रामः गतः, तो कदा गतः, तो सूर्ये अस्तं गते। तो अस्तं गते, तो सूर्यस्य अस्तगमन क्रियया रामस्य गमन क्रिया ज्ञाप्यते, लक्ष्यते। तो यस्य च भावेन भावलक्षणं तत्र सप्तमी भवति। च इत्यनेन षष्ठी अपि भवति। तो कदा तर्हि उच्यते अथ तदनन्तरं यदा राजान्तर राजमार्ग मार्गं सा विवेश, मंचान्तर राजमार्गं सा यदा विवेश तदा तदनन्तरं स्तुते सति, प्रशंसिते सति। कस्मिन् प्रशंसिते सति, तर्हि अस्ति नरदेव लोके। नरदेवाः सन्ति राजानः। राजानः ये भवन्ति ते दशानां दिक्पालानाम् अंशाः भवन्ति। तो दिक्पालांशत्वेन एते भवन्ति देवाः। व्यवहारेऽपि दृश्यते कि यथा वयं लोके पश्यामः, एकस्य कश्चित् वचनं कश्चित् न पालयति,
किन्तु एकः कश्चित् भवति यः प्रशासकः राजा, तस्य वचनं सर्वे पालयन्ति। तत्र किमपि कारणं भवेत्, मम वचनं कश्चित् न अनुसरति, तस्य वचनं सर्वे अनुसरन्ति, तत्र देवांशत्वं वर्तते। अतएव धर्मशास्त्रे अस्ति एते राजानः दिक्पालांशजाः भवन्ति, अतएव दशसु दिक्षु येषां शासनं मन्यते। दिगीश वृन्दांश विभूति ऋषिता इति नैषधि चरिते अस्ति। हाँ, एवं अस्ति। अतः एते नरदेवाः ये सन्ति, नरदेव लोके स्तुते सति, कैः स्तुते सति, बन्दिभिः स्तुते सति। बन्दिना भवन्ति स्तुतिपाठकाः, तैः कीदृशैः बन्दिभिः तो अन्वयज्ञैः। अन्वयः यत्र वर्तते वंशः, तो अन्वयं ये जानन्ति ते अन्वयज्ञाः। कि कति अन्वयाः सन्ति क्षत्रियाणां, कः सोमवंशः कः अस्ति, सोमवंशे कति राजानः अभवन्, एवं च तत्र सूर्यवंशे कति राजानः अभवन्। तो अन्वयं ये जानन्ति, वंशं ये जानन्ति, तो अन्वयज्ञैः बन्दिभिः नरदेवलोके स्तुते। पुनः कीदृशे नरदेवलोके, तो सोमार्क वंश्ये, तो सोमश्च अर्कश्च सोमार्को। हाँ, और तयो और वंशे भवाः वंश्याः, तो सोमार्कयोः वंशे जे भवाः, माने सूर्य चंद्र वंश समुद्भवाः जे राजानः। तो सोमार्क वंशे माने सूर्य चंद्र वंशोद्भवे नरदेवलोके अन्वयज्ञैः बन्दिभिः स्तुते सति। कि यदा बन्दिनः सूर्य वंशोद्भवानां चंद्र वंशोद्भवानां च राज्ञां स्तुतिं कृतवन्तः, तदा तदनन्तरं बन्दिनां स्तवन क्रियया अत्र इंदुमत्याः मंचांतर राजमार्ग प्रवेशः लक्ष्यते ज्ञाप्यते। तस्तुतिः बन्दिनां या अस्ति सा वर्तते ज्ञापिका। तो यस्य भावेन, तो बन्दिनां स्तुति रूपेण भावेन अत्र उपलक्षिता भवति मंचांतर प्रवेश क्रिया। पुनः किं कस्मिन् सति, संचारिते धूमे, संचारिते सम्यक रूपेण चारिते प्रसारिते। कस्मिन् प्रसारिते, तो धूपे, धूपः यदा प्रसारितः अभवत्। कीदृशे धूपे, तो अगरु सारयोनौ। अगरु सारम, अगरु नामकः सुगंधित काष्ठ विशेषः। तो अगरु सारम वर्तते। योनि मतलब कारणम, यस्य योनि शब्दस्य अर्थः कारणम अपि भवति। शास्त्र योनित्वात् इति वेदांत सूत्रे अस्ति। तो योनि कारणम ज्ञापकम। तो अगरु काष्ठजन्ये धूमे, अगरु काष्ठेन उत्पन्नः या वर्तते धूपः, तस्मिन् धूपे संचारिते सति, और पुनश्च तस्मिन् धूपे वैजयन्तीः समुत्सर्पति। वैजयन्तीः प्रति, वैजयन्तीः या वर्तते, वैजयन्त्यः या वर्तन्ते। वैजयन्ती शब्दस्य अर्थः भवति पताका। तो गृहस्य उपरि पताका भवति। तो पताका बहवः सन्ति। तो ता पताकाः प्रति अगरुसारजन्यः धूपः यदा गतवान्, वैजयन्तीः व्याप्तवान्, पताकाः व्याप्तवान्।
अगरू काष्ठ के जलाने से निकला धूप जो है वो जब भवन के माने बड़े बड़े भवनों के छत पर जो है पताकाएं, उन पताकाओं तक वो पहुंच गया। अर्थात यदा वातावरणम सुगंधितम जातम, तो अगरुसार योनौ धूपे संचारिते पुनश्च वैजयन्ती समुत्सर्पति। तो समुत्सर्पति इति वर्तते कृदन्तं पदम अथवा तिङन्तं पदम किम अस्ति अथवा सुबन्तं पदम। क्या है समुत्सर्पति? तो सम उपसर्ग है, उद उपसर्ग है, सृप धातु है, सर्पति है। तो देखिए ये जो है सप्तमी का रूप है सत्री प्रत्ययान्त की, सर्पन सर्पंतो सर्पंता। तो सर्पति इसका अर्थ हुआ फैलते रहने पर, उत्सर्पण करते रहने पर। तो धूपे समुत्सर्पति वैजयंती प्रति समुत्सर्पति सती। तो अथस्तुते बन्दिभिरन्वयज्ञै सोमार्कवंशे नरदेवलोके संचारिते चागुरुसारयोनौ धूपे समुत्सर्पति वैजयन्ती। पुरोपकण्ठोपवनाश्रयाणां कलापिनामोद्धृतनृत्यहेतौ ब्रह्मातशङ्खे मकरोदिगन्धाः सूर्यस्तने मूर्च्छति मङ्गलार्थे। पुनः कस्मिन् सति? तो मूर्च्छति सति। कस्मिन् मूर्च्छति सति? तो तुर्यस्वने। तुर्यम उच्यते वाद्यम। तो तुर्यस्वने माने वाद्य शब्दे, तत्र वाद्यम वादितम। तो वाद्यस्य शब्दः यः अस्ति स तस्मिन् शब्दे मूर्च्छति सति। अत्र मूर्छा इत्यस्य अर्थः वर्तते व्याप्ति, वृद्धिं गते सति, वर्धमाने सति, व्याप्नुवति सति। वाद्य का जो घोष है, उस वाद्य के घोष के व्याप्त हो जाने पर, बढ़ जाने पर, तो तुर्यस्वने मूर्च्छति सति। पुनः यत्र विशेषणं दीयते कीदृशे तुर्यस्वने, तर्हि उच्यते उद्धत नृत्य हेतौ। उद्धतं यत् भवति नृत्यं, तस्य उद्धत नृत्यस्य हेतौ अर्थात कारणे सति। केषाम् उद्धत नृत्यस्य हेतौ? तर्हि उच्यते कलापिनां। कलापिन शब्दस्य अर्थः वर्तते मयूरः। तो मयूराणाम् उद्धत नृत्य हेतौ तुर्यस्वने मूर्च्छति सति, वृद्धिं गच्छति सति, व्याप्नुवति सति। तो कलापिनः कुत्र वसन्ति? तो पुरस्य उपकंठम मने समीपे विद्यमानम यत् वर्तते उद्यानम वनम। तो पुरस्य उपकंठम यत् वर्तते वनम, तदेव वनम वर्तते आश्रयः येषां तेषां कलापिनां। माने नगरोद्यानवासिनां मयूराणाम् उद्धतम् अत्यधिकं यत् भवति नृत्यं, तस्य नृत्यस्य हेतुः आसीत्। कः हेतुः आसीत्? तो वाद्यघोषः।
वाद्य घोषः। तो मयूराणां नृत्यस्य हेतुस्तु भवति मेघ घोषः न तु वाद्य घोषः। तर्हि एतेन किं व्यज्यते यत् वाद्य घोषे मयूराणां मेघ घोषस्य भ्रमः जातः। तो कि मेघः कुतः गर्जति, अतएव मयूराः नर्तनाय प्रवृत्ताः अभवन्। तो उद्धत नृत्य हेतो पुरोपकंठोप वनाश्रयाणां कलापिनाम् उद्धत नृत्य हेतो और पुनः प्रघमात संखे प्रकर्षेण घमाता धमिता बादिता शंखाः यस्मिन् तस्मिन् तुर्यस्वने। वाद्यस्य घोषस्तु अस्त्येव, तत्र वाद्य घोषे शंखानामपि घोषः मिश्रितः वर्तते। बहवः शंखाः तत्र वादिताः। तो प्रकर्षेण घमाताः शंखाः यस्मिन् एतादृशे तुर्यस्वने, पुनः कीदृशे तुर्यस्वने तो मंगलार्थे, मंगलम वर्तते अर्थः प्रयोजनम यस्य तस्मिन्, मंगल प्रयोजनके अथवा मंगलाय इति अर्थेन सह नित्य समासः कर्तव्यः। तो मंगलाय इंदुमत्याः मंगलाय यह वर्तते तुर्यस्वनः, तस्मिन् तुर्यस्वने मूर्छति सति व्याप्नुवति सति। तो कान व्याप्नुवति सति तो दिगंतान दिशाम अंतान, यावत्यः दिशः आसन्त दिशाम अन्तेषु अंत प्रदेशेषु अपि स वाद्यघोषः प्रासरत्, वाद्यघोषः प्रसृतः अभवत्। परितः दिगंतान परितः, परितः वर्तते तत्र, तो दिगंतान परितः द्वितीया वर्तते परितः योगे, तो दिगंतान परितः मंगलार्थे पुरोपकंठोपवनाश्रयाणां कलापिनाम् उद्धत नृत्य हेतो प्रघमात शंखे मंगलार्थे तुर्यस्वने दिगंतान परितः मूर्छति सति। तो तुर्य स्वनस्य दिगंतेषु यत् मूर्छणं वर्तते, व्यापनं वर्तते, व्याप्ति क्रिया, तया व्याप्ति क्रियया अत्र मंचांतर राजमार्ग प्रवेश क्रियाया वर्तते इंदुमत्या सा लक्षिता भवति। एवं अत्र लक्ष्य भूता क्रिया वर्तते का, तो इंदुमती कर्त्रिका मंचांतर राज मार्ग कर्मक प्रवेश रूपा क्रिया अत्र लक्ष्या भवति। और ताम क्रियां काः क्रिया लक्ष्यन्ति, तर्हि अत्र चतस्रः क्रियाः सन्ति, याः लक्षणानि सन्ति, लक्षिकाः सन्ति। तत्र स्तवन क्रिया, बन्दिनां स्तवन क्रिया वर्तते। पुनश्च अगरुधूपस्य संचरण क्रिया वर्तते, संचारण क्रिया। पुनः अगरुधूपस्य वैजयन्ती प्रति समुत्सर्पण क्रिया वर्तते, समीप गमन क्रिया। पुनश्च तत्र तुर्यस्वनस्य या क्रिया वर्तते मूर्छन क्रिया। तो तुर्यस्वनस्य मूर्छन क्रियया धूपस्य वैजयन्ती प्रति उत्सर्पण क्रियया अगरुजन्यस्य धूपस्य संचारण क्रियया एवं बंदिनां स्तवन क्रियया च
उपलक्षिताया अत्र भवति इंदुमतेः मंचांतर राज मार्ग प्रवेश क्रिया। तो एवं अत्र यस्य च भावेन भावलक्षणम् इति सूत्रं कालिदासेन अत्र पाठितं। तन्माध्यमेन काव्यमाध्यमेन तु सर्वं पाठयितुं शक्यते। तस्सा राजान्तरराजमार्गं प्रविश इतः परं यावत् भवति तावत् सारांशः श्रोतव्यः। तस्मिन् विधानातिशये विधातुः कन्यामये नेत्रसतैकलक्षे निपेतुरन्तः कर्णैर्नरेन्द्रा देहैः स्थिता केवलमासनेषु। अत्र तस्मिन् विधानातिशये विधातु अद्य यावत् विधाता ब्रह्मा यावती ही स्त्री ही निर्मितवान ततः सर्वेभ्यः अपि उत्कृष्टा अस्ति का इंदुमती। कोई कारीगर जब बनाता है बार बार एक वस्तु को तो उसमें उसको महारत हासिल हो जाती है और अंतिम कृति अच्छी लगती है। तो इंदुमती एषा वर्तते अंतिमा कृति विधातु। इतः परम काचिदपि सुंदरी मंडे तादृशी न रचिता। तो विधातु ब्रह्मणः विधानातिशयस्य विधानस्य अतिशय रूपा। अतिशय रूपः यहाँ अत्र उक्तम् कन्यामयः। कन्यामयः जः वर्तते पदार्थः स कीदृशः अस्ति तो नेत्र सतैकलक्षः। हजारों आंखें उसी पर टिक गई, इंदुमती पर ही आ गई। जैसे वो प्रवेश किया तो सबकी आंखें उसी पर आ गई। तो नेत्राणाम सतेन, शत शब्दः अत्र वर्तते समूहवाचकः न तो संख्यावाचकः। तो नेत्र सतेन या नेत्र सतये मुख्य रूपेण एक रूपेण लक्ष्ये तस्मिन् कन्यामये विधानातिशये। कन्या रूपः जः विधातु विधानस्य सृष्टेः अतिशयः वर्तते तस्मिन् अतिशये अर्थात् इंदुमत्यां निपेतुः पतितवन्तः के तरी नरेन्द्रा जे आसने उपविष्टाः आसन् ते इंदुमत्यां पतितवन्तः। कथं पतितवन्तः तो अंतःकरणैः मनोभि पतितवन्तः और देहे स्थिताः केवलम् आसनेषु। आसनेषु तेषां देहाः एव आसन्। सर्वेषां मनांसि तत्र आसन् इंदुमत्यां। तो सर्वेषां जनानां नेत्राणि अपि तत्रैव सन्ति। सर्वेषां राज्ञाम् अन्तःकरणानि अपि तत्रैव सन्ति। अत्र कालिदासेन वक्तव्यम् आसीत् यत् नृपाणाम् अन्तःकरणानि निपेतुः इति वक्तव्यम् आसीत् कि नृपाणाम् अन्तःकरणानि यानि आसन् मनांसि तानि पेतुः पतितवन्ति। किन्तु उक्तवान् जन नरेन्द्रः एव पेतुः। नरेन्द्रः एव पेतुः। तो अंतःकरणावच्छिन्नं छिन्नं चैतन्यमेव न आत्मा अस्ति। ते एव तो नरेन्द्राः सन्ति। एवं अत्र भवति कारकवक्रता। अत्र निपतन क्रियायाः कर्तृत्वं वस्तुतः वर्तते अंतःकरणेषु।
किंतु अंतःकरणेषु विद्यमानं कर्तृत्वम् अत्र नरेन्द्रेषु आरोपितम् नरेन्द्रास्तु स्थिताः एव सन्ति तत्र देहेन नरेन्द्र कथनेन देहावच्छिन्नः है आत्मा प्रतीयते देहान्तःकरणावच्छिन्नं चैतन्यम् एव तत्र नरेन्द्र शब्देन बोध्यते तत्र अंतःकरण रूपः अंशः अत्र आगतः पुनश्च देहमात्रेण ते तत्र मृता इव देहमात्रेण तत्र स्थिताः आसन् एवम् आसन् भगवता कृष्णेन रासलीला अपि कृता तथैव आसीत् देहमात्रेण यत्र तत्र सर्वे स्थिताः सन्ति सर्वेषाम् अन्तःकरणानि भगवती कृष्णे एव संलग्नानि सन्ति तो अध्यात्म दृष्ट्या यदि विचारणीयं तो आत्म चैतन्यं चिति ही वर्तते इंदुमती तो चिति ही आगच्छति तो सर्वेषाम् अन्तःकरणानि तत्रैव निपेतुः देहमात्रेण तत्र ते स्थिताः तस्मिन् विधानातिशये विधातुः कन्यामये नेत्रसदैकलक्ष्ये निपेतुरन्तःकरणे नरेन्द्रा एवं एतदनन्तरम् अस्मिन् सर्गे तत्र स्थितानां नरेन्द्राणां श्रृंगार चेष्टा वर्णिता तादृशी धातुः विधानातिशयः वर्तते सर्वोत्कृष्टा रमणी स्थिता वर्तते तर्हि तारुण्यं जेषु अस्ति ते किमपि करिष्यन्ति एव चेष्टाः प्रदर्शयन्ति तो चेष्टाः श्रृंगार चेष्टाः तेषां पृथक् पृथक् बभूवुः इति वर्णनं वर्तते तां प्रत्यभिव्यक्त मनोरथानां महीपतीनां प्रणयाग्रदूत्या प्रवाल शोभा इव पादपानां श्रृंगार चेष्टा विविधा बभूवुः श्रृंगार चेष्टा विविधा तत्र बभूवुः केषां तो महीपतीनां तत्तां प्रति येषां मनोरथः अभिव्यक्तः आसीत् तां प्रति अभिव्यक्त मनोरथानाम् अभिव्यक्तः अस्ति मनोरथः अथवा मनोरथाः अभिव्यक्ताः सन्ति कि इयं यदा लप्स्यसे तदा अनयासः एवं विहारं करिष्यामि एवं कथयिष्यामि एवं करिष्यामि तस्याः पादौ प्रक्षालयिष्यामि रुष्टा भविष्यति तदा एवं तत्र मानापनोदनं करिष्यामि तो बहवः मनोरथाः आसन् ते मनोरथा व्यक्ता कथं भवन् अभवन्त चेष्टा भी अभिव्यक्ताः मनोरथा भवन् और चेष्टा का भवति तो प्रणयाग्रभूत्यः चेष्टा श्रृंगार चेष्टा भवन्ति प्रणयस्य याचनायाः अथवा प्रेम्णः अग्रभूत्यः दूती भवति सूचनां ददाति सूचयति तथैव श्रृंगार चेष्टा या वर्तते सापि सूचयति एवं कर्णेन सूचयति कि किं वक्तुम् इच्छति अत्र एवं कर्णेन तो कथं तो प्रवाल शोभा इव पादपानां यथा वृक्षा भवन्ति तो वृक्षेषु किशलयानि भवन्ति नवपल्लवा भवन्ति तेन प्रतीयते यत् वृक्षे किं भविष्यति इदानीं तो प्रवाल शोभा यथा पादपानां ये गुणाः सन्ति यत् यानि फलानि भविष्यन्ति तेषां सूचिका यथा प्रवाल शोभा भवति तथा श्रृंगार चेष्टा तेषां बभूव तर्हि एकस्य चेष्टा कीदृशी आसीत् तत्र वर्णनं वर्तते कश्चित् कराभ्याम् उपगूढनालम् आलोलमताधिकविलेहम् रजोभिरन्तः परिवेशमन्ते लीलारविन्दं भ्रमयां च
कश्चित राजा स्वकरे कमल पुष्पम गृह्णाति तो कमल पुष्पे नालः भवति तो कमल पुष्पम एवं गृहीत्वा कराभ्याम द्वाभ्याम कराभ्याम स उपगूढ़म तो कश्चित कराभ्याम उपगूढ़ नालम आलोल पत्राभिहत द्विरेफम लीलारविंदम भ्रमयांचकार लीलारविंदम क्रीडार्थम अरविंदम यथा कश्चित गच्छति न तो हस्ते किमपि गृहीत्वा गच्छति तो पुष्पमेव वर्तते कमलम तमेव गृहीत्वा तदेव गृहीत्वा स तत्र आगता तो लीलारविंदम यद् वर्तते तद् भ्रमयांचकार एवं भ्रमणं कारितवान् तो लीलारविंदम भ्रमयांचकार कीदृशं लीलारविंदम आसीत् तो कराभ्याम भ्रमयांचकार या कराभ्याम उपगूढ़ नालम नालः जह वर्तते स उपगूढ़ः वर्तते कराभ्याम और पत्राणि यानि सन्ति चंचलानि तत्र द्विरेफा सन्ति भ्रमराः सन्ति कमलनाले तो आलोल पत्राभिहत द्विरेफा तो आलोलै पत्रै कमलदलै यदि हताः भवन्ति द्विरेफाः येन तत् लीलारविंदम लीलारविंदम तादृशम् आसीत् यत् लीलारविंदम चंचलैः पत्रैः पततः भ्रमरान् निवारयति इतः करोति मयि न पततु तो भ्रमयांचकार पुनः तस्मात् कमलात् रजांसि मने परागाः निःसरन्ति तेन भ्रमणेन परागाः अपि परितः भ्रमन्ति कमलस्य उपरि तर्हि अन्तः परिवेशबन्धी रजोभिः अन्तः परिवेशबन्धी ईदृशं लीलारविन्दं यदासीत् तद् भ्रमयां चकार तब अनया चेष्टया कः अभिप्रायः तस्य राज्ञः आसीत् लीलारविन्द भ्रमणेन स किं वक्तुम् इच्छति इन्दुमतीं प्रति अत्र मल्लिनाथ लिखति यद् करस्थलीलारविन्दवत्वया अहं भ्रमयितव्यः कि इस अरविंद को जैसे मैं अपने मन के अनुसार घुमा रहा हूँ तैसे तुम मेरी पास आ जाओ पत्नी बन जाओ तुम भी मुझे इसी तरह घुमाना जहाँ जहाँ चक्कर लगवाना मैं करूंगा सब तो करस्थ लीलारविन्दवत् त्वया अहं भ्रमयितव्या अहं त्वां न भ्रमयिष्यामि त्वया अहमेव भ्रमयितव्या अहं तव दासः भविष्यामि इति लीलारविन्द भ्रामणेन स्वाभिप्रायं स अकथयत् राजा अकथयत् किंतु इंदुमती न दृष्टवती तो इंदुमत्या किं बुद्धम तो इंदुमत्या बुद्धम जत हस्त घूर्णकोयम ये तो हाथ घुमाने वाला व्यक्ति तो हस्त घूर्णकोयम अपलक्षण कहा जो व्यर्थ में हाथ ऐसे ऐसे घुमाते रहे उसका लक्षण अच्छा नहीं माना जाता तो हस्त घूर्णकोयम अतः अयम त्याज्य तस्य लक्षणं सम्यक नास्ति नास्ति इति इंदुमत्या बुद्धम कि हस्तं भ्रमयति अतः अयं न वर्णीयः पुनः अग्रे गतवती सा पुनः अपरः यः आसीत् राजा स किं कृतवान् तो विस्त्रस्तमंसादपरो विलासी रत्नानुविद्धाङ्गदतो प्रारम्भमुद्देश्य यथावकाशं न्यायसाधीकृतवक्त्रः कश्चित् विलासी यः राजा अपरः राजा स किं कृतवान् तो निनाय प्रापितवान् तर्हि किं प्रापितवान्
तर्हि यत्र अस्ति विस्रस्तम अंशात विस्रस्तम, अंशात मने स्कंधात, स्कंधात यद विस्रस्तम पतितम वर्तते प्रालंबम लंबमाना वर्तते स्रक माला। तो प्रालंबम यद वर्तते लंबमाना या स्रक वर्तते, तो सृजम यत वर्तते तो तत्सास्रक अंशात पतिता आसीत्, स्कंधात पतिता आसीत्। तो अपरविलासी प्रालंबम उत्कृष्य उपरि कृत्वा यथावकाशं स्यात् तथा उपरि निनाय। तो अपरः विलासी रत्नानुविद्धांगद कोटि लग्नम, रत्नेन अनुविद्धः खचितः यः वर्तते अंगदः, अंगदो नाम अत्र बाहुभूषणम्, तस्य बाहु अंगदस्य कोटौ अग्रभागे लग्नम यत् वर्तते प्रालंबम, तत् प्रालंबम उत्कृष्य, और यत् प्रालंबम अंशात विस्रस्तम पतितम आसीत् तत् उत्कृष्य यथावकाशम तत्र चकार। पुनः कथम चकार? तो साचीकृत चारुवक्त्र, साचीकृतः माने साचीकृतम वक्रीकृतम चारु रमणीयम वक्त्रम येन, अर्थात अंगदे तत्माल्यम आसीत्, तो एवं कृत्वा अंशात विस्रस्तम यत् वर्तते अंगद कोटो लग्नम यत् वर्तते प्रालंबम, तत् प्रालंबम उपरि स कृतवान् इति यत्र वर्णितं वर्तते। प्रालंब शब्दस्य अर्थः अत्र अस्ति ऋजुलंबिनीं सृजम्। प्रालंबम ऋजुलंबी स्यात् कंठात्। हाँ, और दूसरा पाठ देते हैं, अन्य पाठ अस्ति प्रावारम। तो प्रावारम माने उत्तरीयम, तदेव अंगद कोटौ लग्नम तएवं कृत्वा उपरि स कृतवान्। अत्र लिखति कि प्रावारोक्षेपण छलेन अहं त्वामेव परिरप्स्येति। अत्र प्रावार पाठः गृहीतः, प्रावारः प्रावारं प्रालंबम इत्यस्य स्थाने। अतः यथा उत्तरीयम् उपरि क्षिप्तं भवति, माल्यम् उत्क्षिप्तं भवति, तो एतद् उत्क्षिप्य माने एतत् त्यक्त्वा अहं त्वामेव परिरप्स्ये, अर्थात तव आलिंगन मध्ये प्रावारोपि व्यवधानं न कुर्यात्, अतः त्वामेव अहम् आलिंगनं करिष्यामि इति नृपस्य अभिप्रायः अत्र अस्ति। तर्हि इंदुमती ज्ञातवती अयं तु मत गोपयिष्यति, मुझसे ये छिपा लेगा, सब बात ये कहेगा नहीं, क्योंकि गोपनीयम किंचित अंगे अस्ति, अस्य अंगे किमपि गोपनीयम वस्तु वर्तते, अतएव एवं कृत्वा पुनः प्रावारं यथास्थानं स्थापयति। अतः गोपनीयम किंचित अंगे अस्ति, ततः अयं प्रावृणुते, तस्मात् कारणात् यहं आच्छादयति, अर्थात अस्य अंगे किमपि गोपनीयं वस्तु भवेत्, तदेव तद् वस्तु अयं गोपयति इति विचार्य इंदुमती अग्रे गता, कि माम् उद्दिश्य इयं किमपि न करोति। पुनः अग्रे अस्ति, कश्चित् राजा आसने उपविष्टः अस्ति, तत्र तस्य चरणः स्थितः वर्तते हेमपीठे, तत्र किं करोति, अंगुलीभिः लिखति, तत्र रेखां करोति अधः, तत् कथयति आकुञ्चिताग्राङ्गुलिना ततोऽन्यः किञ्चित् समावर्जितने
पादेन चरणेन हैमं पीठम विलिलेख। हैमं पीठम माने स्वर्ण पीठम विलिलेख। अत्र कर्मत्वं वर्तते हैम पीठे। तो हैम पीठे पादेन तो किमपि न लेखितुं शक्यते, पदाङ्गुलिना लेखितुं न शक्यते। यदा कश्चित् ब्रूयात् स भूमिं लिखति, उपविश्य भूमिं लिखति, एतेन प्रतीयते ते निरर्थकं कार्यं करोति। किमपि कुत्रचित् तस्य मनः नास्ति तो भूमौ रेखां करोति, किन्तु यदा भूमौ लिखति इति उच्यते तदा तु भूमौ किमपि अन्यदपि लेखितुं शक्यते। लिखन्नास्ते भूमिं बहिरवनतः प्राणदयिता इति काव्यप्रकाशेऽपि अस्ति। तो कर्मता यत्र वर्तते तत्र किमपि किं कर्तव्य विमूढता इत्यादिकं प्रतीतं भवति। तो एतावदेव भवतु। पादेन हैमं विलिलेख पीठम। लेखने चरणांगुलीनाम आकुंचनं भवति, संकोचः भवति। तेन संकोचेन अंगुलयः एवं भवन्ति। यदा संकोचः भवति तर्हि एवं पादांगुल्यः एवं इतः आगच्छन्ति। तो एतेन किं सूचयति कि त्वं मम पार्श्वे आगच्छ। तो चरणांगुली भी आह्वयति, चरणांगुली भी आह्वयति। तर्हि अत्र मल्लिनाथेन लिख्यते यत् पादांगुलीनाम् आकुंचनेन त्वं मत्समीपम् आगच्छ इति नृपाभिप्रायः। तो नृपस्य अयम् अभिप्रायः अस्ति। किन्तु जब भूमि लेखकः भवति एतादृक् कर्म करोति तस्य लक्षणं सम्यक् न भवति, भाग्यशाली न भवति। तो भूमि विलेखकोऽयम् अपलक्षणकः इति इन्दुमत्याशयः। अनेन प्रतीयते इन्दुमती या चलति तत्र कदाचित् राज्ञां चरणौ पश्यति, कदाचित् भुजौ पश्यति। तो चरणौ मन्ये पश्यन्ति यासीत्, अतः एवं पादेन से कृतवान् की तो यदस्तु लिखति भूमि विलेखनं तु लक्ष्मी विनाश हेतु। जहाँ भूमि में लिखति निष्प्रयोजनम् और कृषकः लिखति तर्हि लिखतु तत्तु सप्रयोजनं वर्तते भूमि लेखनं कर्षणं। तो भूमि लेखनं तो लक्ष्मी विनाश हेतु। अयं तो दरिद्रः अस्ति, दरिद्रः भविष्यति, तद् दरिद्र पार्श्वे कथम् अहम् आयाम् इति न। तो निवेश्य वामं भुजमासनार्धे तत्सन्निवेशादधिकोन्नतांशः कश्चित् वृत्तत्रिकभिन्नहार कुर्यात् समाराधनतत्परो। कश्चित् यः आसीत् स वामं भुजम् आसनार्धे स्थापयित्वा मित्रेण सह भाषते, मित्रेण सह भाषते। तो वामं भुजम् आसनार्धे निवेश्य, और आसनार्धे यदा निवेशितं तदा एकः अंशः यः वर्तते स उन्नतः जातः। तत्सन्निवेशात् अधिकोन्नतांशः, अधिकः उन्नतः अंशः यस्य सः। और कश्चित् अस्ति स राजा विवृत्तत्रिकभिन्नहारः। विवृत्तं वर्तते त्रिकं, त्रिकं उच्यते मेरुदण्डः। तो मेरुदण्डः एवं वक्रः जातः, तत्र हारः अपि भिन्नः जातः। तर्हि विवृत्ते त्रिके मेरुदण्डे भिन्नः वर्तते हारः, यस्य सः सुहृत् समाभाषण तत्परो। सुहृदा सह आभाषणे तत्परः अभूत्। तो एवं मित्रेण सह स वार्तां करोति। तब दक्षिण भागे भी
उपस्थितः आसीत् मित्रं तर्हि एवमपि कर्तुं शक्यते, किन्तु वाम भागे एवं कृतवान्, अर्थात् त्वां वामाङ्गीं करिष्यामि, वाम भागे स्थापयिष्यामि निरन्तरं। तर्हि अत्र त्वया वामाङ्गे निवेशितया सहैव वार्तां करिष्ये, कि वामाङ्गे त्वां निवेश्य एव वार्तां करिष्ये। पत्नी सर्वदा वामाङ्गे भवति, किन्तु धार्मिक कृत्येषु अभिषेकादौ दक्षिण भागे, तो दक्षिण भागे निवेश्य वार्तां करिष्यामि तदा तु ज्ञास्यति अयं तु धार्मिकः तपस्वी बाबाजी अस्ति। वाम भागे करिष्यामि, तर्हि वामाङ्गे एव निवेशितया त्वया सैव वार्तां करिष्यामि इति नृपाभिप्रायः। किन्तु इन्दुमत्या ज्ञातं यत् परम दृष्ट्वा पराङ्मुखोऽयं न कार्यकर्ता, दूसरे अन्यं दृष्ट्वा अयं पराङ्मुखः भवति, तो मां दृष्ट्वा पराङ्मुखः भवति, तो अयं कार्यकर्ता नास्ति। यः कश्चित् समितौ कार्यं कर्तुं न इच्छति स पराङ्मुखः भवति। यदि मीटिंग भवति न कि एतत् कार्यम् एवं कर्तव्यं तद् यत् कर्तुं न इच्छति तत् मित्रेण सह वार्तां करोति, एवं करोति कि एतत् अहं न करिष्यामि, तो कार्यकर्ता नास्ति इति तस्याः वर्तते अभिप्रायः। अतः स कश्चित् नरेन्द्रः तया त्यक्तः। तो विलासिनी विभ्रमदन्तपात्रम् आपाण्डुरं केतकबर्हमन्यः अन्यः कश्चित् राजा आसीत्, स केतक पुष्पदलम् आसीत्। तत् केतक दलं सः नखाग्रैः विपाटयामास। तो विपाटयामास युवा नखाग्रैः, तो अन्यः युवा विपाटयामास, किन्तु केतक बर्हं, केतक पत्रं, केतक दलम् इत्यत्र बर्ह शब्दस्य अत्र दलरूपः अर्थः कृतः अस्ति। तो केतक दलं विपाटयामास। तो कीदृशं केतक दलम् आसीत्, तो विलासिनी विभ्रमत् दन्तपत्रं, विलासिन्यः या भवन्ति सा शोभावर्धनार्थं दन्तपत्रस्य रचनां कुर्वन्ति। तो दन्तपत्र सदृशं यद् आसीत्, यत् आपाण्डुरम् आसीत्, और एवं तत् केतक दलं स विदारयामास। कथं, तो प्रियानितंबो चिदसन्निवेशैः नखाग्रैः, तस्य नखाग्राणि यानि आसन् तानि अभ्यस्तानि आसन्। तस्य राज्ञः अनेकाः महिष्यः राज्ञः आसन्। तो अनेकासां महिषीणां नितंबस्य अग्रे स नखक्षतं करोति स्म। तस्य नखाग्राणि यानि सन्ति तानि प्रियायाः नितंबेषु या प्रियाणां नितंबेषु उचिताः वर्तन्ते, अभ्यस्ता। उचित शब्दस्य अत्र अर्थः वर्तते अभ्यस्ता। बहुत्र कालिदासेन उचित शब्दस्य अभ्यस्त अर्थः कृतः। तो अभ्यस्तः वर्तते, अभ्यस्ताः सन्ति निवेशाः येषां तैः नखाग्रैः केतकबर्हं स विपाटयामास। तो अनेन किम्, अहं तव नितंब एवं नखव्रणादीन् दास्यामि। तो नखव्रणादीन् माने नखक्षतादीन् करिष्यामि। तो नितंब भागे अयम् अतीव जडः प्रतीयते। और एवं मल्लिनाथ लिखति कि तस्य नखाग्राणि अभ्यस्तानि सन्ति। ते नखा स्थाप्यन्ते
प्रियानितम भागे एव तभ्यासः यस्य यादृशः भवति स तादृशमेव कर्म करोति अतः नखाग्राणि अस्य तथैव विधास्यन्ति तवापि इति निपासयः पुनः अयमपि अपलक्षणकः वर्तते कि तृणच्छेदकवत् पत्रपाटकः तृणच्छेदकः यः भवति अकारणं तृणं छिनति कश्चित् गच्छति तृणं गृहीत्वा एवं कर्तयति फिर पुनः मुखे स्थापयति एवं कृत्वा प्रक्षिपति तो तृणच्छेदकवत् अयं पत्रपाटकः यः वर्तते केतकी पत्रस्य विदारकः सोऽपि अपलक्षणकः वर्तते लक्षणं नास्ति अस्य कुलक्षणः अयं वर्तते यदि कुलक्षणः अयमपि त्याज्यः इति अस्ति अब टाइम आप बता देंगे उसे सयाताम्रतलेन कश्चित् करेण रेखाधरणांशनेन रत्नांगुलीय प्रभयानुविद्धा तो कश्चित् करेण अक्षान् उदीरयामाश तस्य हस्ते अक्षायासन पाशा युद्ध क्रीड़ा साधन भूता पाशा तस्य करे आसन तस् करेण अक्षान् उदीरयामाश एवं उदच्छालयत् तर्हि सलीलम् अक्षान् उदीरयामाश अक्षाः केन उदीरयामाश तब करेण तब करे कीदृशेन करेण तो रेखा ध्वजलाञ्छनेन रेखा आसीत् तत्र ध्वजः तो लाञ्छनं चिह्नं यत्र आसीत् तो रेखा ध्वजलाञ्छनेन और कुशेशया ताम्रकरेण कुशेशयम् उच्यते कमलम् कुह वर्तते पृथ्वी तस्मिन् यत् सेते तो कुशं वर्तते जलम कुशे जले यत् सेते तत् कुशेशयं कमलम् तद्वत् आताम्रम माने रक्तवर्णं वर्तते तलम यस्य तेन करेण और तेन करेण अक्षान् उदीरया माश पुनः कीदृशान् अक्षान् तत्र रत्न जटितं रत्न जटिताः ऊर्मिकाः माने अंगुलीयकं तत्र आसीत् रत्न जटितं अंगुलीयकं तो रत्नांगुलीयाः माने रत्नांगुलीयाः रत्न जटिता ऊर्मिकाः याः सन्ति तासां प्रभया अनुविद्धा माने संबद्धाः जे सन्ति अक्षाः तान् अक्षान् प्रभया व्याप्तान् तान् अक्षान् स उदीरया माश तो उदीर उत उपरि ईर प्रेरणे वर्तते ते उत उपरि प्रेरयामाश माने उच्चिक्षेप क्षेपनं कृत्वा एवं रेखा ध्वजम् अपि वर्तते तर्हि अनेन सूच्यते यत् अहं त्वया सह एवं रंसे मैं तुझे हाथ पर रखूंगा हाथ पर उछालूंगा पासे यदा यथा अहम रमे तथैव अहं त्वया सहैव रंसे इति नृपाभिप्रायः और इंदुमत्या जातम यत् अक्ष चातुर्ये का पुरुषो अयं तु पुरुषः वर्तते कातरः वर्तते द्युत क्रीडां करोति अक्षयर्मा दिव्ये इति श्रुति निषेधात् लिखति द्युत क्रीडा न कर्तव्या एवं अग्रिमा श्रृंगार चेष्टा वर्तते श्रृंगार चेष्टा पुनः समाप्ता भवति राज्ञां पुनः अग्रे गच्छति
कश्चित् यथा भागमवस्थितेऽपि स्वसन्निवेशात् व्यतिलङ्घिनीव वज्रांशुगर्भाङ्गुलिरन्ध्रमेकं व्यापारयामास करं किरीटे। तो कश्चित् अस्ति स किरीटे करं व्यापारयामास। किरीटे एवं करं व्यापारयामास। तो किरीटे करस्य व्यापारः तदा भवति यदा किरीटं वक्रं भवति अथवा संभाव्यते किरीटस्य पतनं भविष्यति, तदा एवं कृत्वा धार्यते। किन्तु किरीटं तु यथावत् स्थितम् आसीत्, तो यथाभागम् अवस्थितेऽपि किरीटे हाँ स्वसन्निवेशात् व्यतिलङ्घिनी इव वज्रांशु गर्भांगुलिः वज्रांशु गर्भांगुली रन्ध्रम् एकं करं किरीटे स व्यापारयामास। तो अनेन शिरसि अकारण करनिवेशेन किम् कः अभिप्रायः द्योत्यते तर्हि कथयति किरीटवन् मम शिरसि स्थितामपि त्वां भारं न मन्ये। कि यदा त्वं मम शिरसि आरोक्ष्यसि तदा अहं भारं न मन्ये। यथा किरीटं मम भारः तो किरीटं भारः नास्ति। शिरसि धारयिष्यामि, आनन्दं भविष्यामि, त्वं किरीटवत् मम अलङ्कारः भविष्यसि। तो इति नृपाभिप्रायः ज्ञातः। अत्रापि इदमेव इन्दुमत्या ज्ञातं शिरसि न्यस्तहस्तोऽयम् अपलक्षणः। एवं कृत्वा यदि कश्चित् तिष्ठेत् तो तेन सह का विवाहं करिष्यति। तो शिरसि न्यस्तहस्तः अयम् अपलक्षणः इति इन्दुमत्यभिप्रायः। एवं कालिदासेन शृङ्गारचेष्टाः तत्र नृपाणां या अभूवन् ताः वर्णिताः। अग्रे तु सुनन्दा अवदत्। या सुनन्दा अस्ति तस्याः मातुः सखी वर्तते, राज्ञां परिचयकारिणी वर्तते। तो पूर्वं सा मगधेश्वरस्य समीपं गतवती। और पुनः सुनन्दा या वर्तते प्रगल्भा वर्तते, प्रौढ़ा वर्तते। एवं च प्रतिहार रक्षी अस्ति। और जा सर्वेषां नृपाणां चरित्रं वंशं च जानाति। ततो नृपाणां श्रुतवृत्तवंशा पुंवत् प्रगल्भा पुरुषवत् प्रगल्भा प्रतिहार रक्षी प्राक्सन्निकर्षं मगधेश्वरस्य नीत्वा कुमारीम् अवदत् सुनन्दा। एवं अब राज्ञां वर्णनं वर्तते। तो मगधेश्वरस्य, तो अंगदेशस्य, उत्कलस्य एवं पाण्ड्यस्य एवं समेषां राज्ञां वर्णनं वर्तते। अन्ते पुनः गच्छति संचारिणी दीपशिखे वरात्रौ और अजम शाह गृणोति। समय अस्ति धन्यवादाः अनुचरणेभ्यः। वस्तुतः अयमेव क्रमः।